अथ श्रीविष्णुस्तुतिः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैः सत्त्वैवेदः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणा देवाय तस्मै नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलाशयिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकार्येषु माधवम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। नमो मर्तस्य कूर्मादीनानावतारै जगद्रक्षणायोद्धताय त्रिहत्रे जगद्बन्धवे बन्धहत्रे च भद्रे जगद्विपल्लवोपस्थितौ पालयित्रे यदा वेदपन्था सत्त्वदीयः पुराणः प्रभज्येत पाखण्डचण्डोग्रवादैः तदा देवदेवेश सत्त्वेन सत्त्वं वपुस्रचारु निर्माय रक्षां विधत्से भूम्यम्बुतेजो नीलखात्मकं यत् ब्रह्माण्डमेतत् प्रविशन्निव त्वं चराचरं जीव इति प्रसिद्धिं गतोऽसि तस्मान् भवत्परं यत् रक्षस्वनाथ लोकां सत्वं तपसोग्रेण पद्मया दह्यमानान् गतानन्दान् रक्षितासि स्वरो यतः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तूनवन्ति दिव्यैः सत्त्वैवेदः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणा देवाय तस्मै नमः त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलाशयिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकारेषु माधवम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते नमो मर्तस्य कूर्मादीनानावतारै जगद्रक्षणायोद्धताया त्रिहत्रे जगद्बन्धवे बन्धहत्रे च भद्रे जगद्विपल्लवोपस्थितौ पालयित्रे यदा वेदपन्था सत्त्वदीयः पुराणः प्रभज्येत पाखण्डचण्डोग्रवादैः तदा देवदेवेश सत्त्वेन सत्त्वं वपुस्रचारु निर्माय रक्षां विधत्से भूम्यम्बुतेजो नीलखात्मकं यत् ब्रह्माण्डमेतत् प्रविशन्निव त्वं चराचरं जीव इति प्रसिद्धिं गतोऽसि तस्मान् भवत्परं यत् रक्षस्वनाथ लोकां सत्वं तपसोग्रेण पद्मया दह्यमानान् गतानन्दान् रक्षितासि स्वरो यतः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः
यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तूनवन्ति दिव्यैः सत्त्वैवेदः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणा देवाय तस्मै नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलाशयिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकारेषु माधवम् षोडशैतानि नमानि प्रातरुत्थाय यः पठेत् सर्वपापविनिमुक्तो विष्णुलोके महीयते। नमो मर्तस्य कूर्मादीनानावतारै जगद्रक्षणायोद्धताया त्रिहत्रे जगद्बन्धवे बन्धहत्रे च भद्रे जगद्विपल्लवोपस्थितौ पालयित्रे यदा वेदपन्था सत्त्वदीयः पुराणः प्रभज्येत पाखण्डचण्डोग्रवादैः तदा देवदेवेश सत्त्वेन सत्त्वं वपुस्रचारु निर्माय रक्षां विधत्से भूम्यम्बुतेजो नीलखात्मकं यत् ब्रह्माण्डमेतत् प्रविशन्निव त्वं चराचरं जीव इति प्रसिद्धिं गतोऽसि तस्मान् भवत्परं यत् रक्षस्वनाथ लोकां सत्त्वं तपसोग्रेण पद्मया दह्यमानान् गतानन्दान् रक्षितासि स्वरो यतः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तूनवन्ति दिव्यैः सत्त्वैवेदः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणा देवाय तस्मै नमः।
त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्याद्रविणं त्वमेव त्वमेव सर्वं मम देवदेव औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलाशयिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकारेषु माधवम् षोडशैतानि नमानि प्रातरुत्थाय यः पठेत् सर्वपापविनिमुक्तो विष्णुलोके महीयते नमो मर्तस्य कूर्मादीनानावतारै जगद्रक्षणायोद्धताया त्रिहत्रे जगद्बन्धवे बन्धहत्रे च भद्रे जगद्विपल्लवोपस्थितौ पालयित्रे यदा वेदपन्था सत्त्वदीयः पुराणः प्रभज्येत पाखण्डचण्डोग्रवादैः तदा देवदेवेश सत्त्वेन सत्त्वं वपुस्रचारु निर्माय रक्षां विधत्से भूम्यम्बुतेजो नीलखात्मकं यत् ब्रह्माण्डमेतत् प्रविशन्निव त्वं चराचरं जीव इति प्रसिद्धिं गतोऽसि तस्मान् भवत्परं यत् रक्षस्वनाथ लोकां सत्त्वं तपसोग्रेण पद्मया दह्यमानान् गतानन्दान् रक्षितासि स्वरो यतः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तूनवन्ति दिव्यैः सत्त्वैवेदः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणा देवाय तस्मै नमः त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्याद्रविणं त्वमेव त्वमेव सर्वं मम देवदेव औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं
युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलाशयिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकारेषु माधवम् षोडशैतानि नमानि प्रातरुत्थाय यः पठेत् सर्वपापविनिमुक्तो विष्णुलोके महीयते। नमो मर्तस्य कूर्मादीनानावतारै जगद्रक्षणायोद्धताया त्रिहत्रे जगद्बन्धवे बन्धहत्रे च भद्रे जगद्विपल्लवोपस्थितौ पालयित्रे यदा वेदपन्था सत्त्वदीयः पुराणः प्रभज्येत पाखण्डचण्डोग्रवादैः तदा देवदेवेश सत्त्वेन सत्त्वं वपुस्रचारु निर्माय रक्षां विधत्से भूम्यम्बुतेजो नीलखात्मकं यत् ब्रह्माण्डमेतत् प्रविशन्निव त्वं चराचरं जीव इति प्रसिद्धिं गतोऽसि तस्मान् भवत्परं यत् रक्षस्वनाथ लोकां सत्वं तपसोग्रेण पद्मया दह्यमानान् गतानन्दान् रक्षितासि स्वरो यतः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तूनवन्ति दिव्यैः सत्त्वैवेदः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणा देवाय तस्मै नमः त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलाशयिनां जलमध्ये वराहं च पर्वते रघुनन्दनं
गमने वामनं चैव सर्वकारेषु माधवं षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। नमो मर्तस्य कूर्मादीनानावतारै जगद्रक्षणायोद्धताया त्रिहत्रे जगद्बन्धवे बन्धहत्रे च भद्रे जगद्विपल्लवोपस्थितौ पालयित्रे यदा वेदपन्था सत्त्वदीयः पुराणः प्रभज्येत पाखण्डचण्डोग्रवादैः तदा देवदेवेश सत्त्वेन सत्त्वं वपुस्रचारु निर्माय रक्षां विधत्से भूम्यम्बुतेजोनिलखात्मकं यत् ब्रह्माण्डमेतत् प्रविशन्निव त्वं चराचरं जीव इति प्रसिद्धिं गतोऽसि तस्मान् भवत्परं यत् रक्षस्वनाथ लोकां सत्वं तपसोग्रेण पद्मया दह्यमानान् गतानन्दान् रक्षितासि स्वरो यतः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तूनवन्ति दिव्यैः सत्त्वैवेदः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणा देवाय तस्मै नमः त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव औषधे चिन्तये विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलाशयिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकारेषु माधवं षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। नमो मर्तस्य कूर्मादीनानावतारै जगद्रक्षणायोद्धताया त्रिहत्रे
जगद्बन्धवे बन्धहर्त्रे च भर्त्रे जगद्विपल्लवोपस्थितौ पालयित्रे यदा वेदपन्था सत्त्वदीयः पुराणः प्रभज्येत पाखण्डचण्डोग्रवादैः तदा देवदेवेश सत्त्वेन सत्त्वं वपुस्रचारु निर्माय रक्षां विधत्से भूम्यम्बुतेजोनिलखात्मकं यत् ब्रह्माण्डमेतत् प्रविशन्निव त्वं चराचरं जीव इति प्रसिद्धिं गतोऽसि तस्मान् भवत्परं यत् रक्षस्वनाथ लोकां सत्त्वं तपसोग्रेण पद्मया दह्यमानान् गतानन्दान् रक्षितासि स्वरो यतः।